श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं षट्चत्वारिंशः सर्गः। सीतान्वेषणाय कापेयं सन्दिशः सुग्रीवस्याखिल भूमण्डल वेदितृत्वम् अनुभूतत्वता राघवेण कुतस्थो अखिलभुवन विज्ञानमिति पृष्टः। सुग्रीवो वालिदुन्दुभि युद्धम् उपक्रम्य तन्मूलमात्मनो वालिविद्वेष मुल्लिकं स्तेनानुद्रतो अहम् अखिलमहीमण्डल पर्यावर्तनम् अन्वभवत्मिति समाधते। गतेषु वानरेन्द्रेषु रामसुग्रीवमब्रवीत् कथं भवान् विजानीते सर्वं वै मण्डलं भुवः। सुग्रीवश्च ततो रामम् उवाच प्रणतात्मवान् श्रूयतां सर्वमाख्यास्ये विस्तरेण वचो मम। यदा तु दुन्दुभिं नाम दानवं महिषाकृतिं प्रतिकालयते का वाली मलयं प्रति पर्वतं तदा विवेश महिषो मलयस्य गुहां प्रति विवेश वाली तत्रापि मलयं तञ्जिगांसया। ततोऽहं तत्र निक्षिप्तो गुहाद्वारि विनीतवन् न चरिष्क्रामतो वाली तदा संवत्सरे गते ततः शतजवेगेन आपुपूरे तदा बिलं तदहं विस्मितो दृष्ट्वा भ्रातुः शोकविषादितः। अताहं गतबुद्धिस्तु सुव्यक्तं निहतो गुरुः शिलापर्वतसङ्काशा बिलद्वारि मया कृता अशक्नुवन् निष्क्रमितुं महिषो विनशिष्यति। ततोऽहमागां किष्किन्धां निराशस्तस्य जीविते राज्यं तु सुमहत् प्राप्य तारां च रुमया सह मैत्रीश्च सहितस्तस्य वसामि विगतज्वरः। आजगाम ततो वाली हत्वा तं वानरशभः ततोऽहमदां राज्यं गौरवाद्भय भययन्त्रितः। समां जिगां सुर्दुष्टात्मा वाली प्रव्यतितेन्द्रियः परिकालयते वाली धावन्तं सचिवैः यः परिकालयते वाली धावन्तं सचिवैः यः। ततोऽहं वालिना तेन सोनुबद्धः प्रदावितः नदी च विविधाः पश्यन् वनानि नगराणि च आदर्शतलसङ्काशा ततो वै पृथिवीमया अलातचक्रप्रतिमा दृष्टा गोष्पदवत्कृता। पूर्वां दिशां ततो गत्वा पश्यामि विविधान् द्रुमान् पर्वतान् सदरीन् रम्यान् सरांसि विविधानि च। उदयं तत्र पश्यामि पर्वतं धातुमण्डितं क्षीरोदं सागरं चैव नित्यमप्सरसालयं परिकाल्यम् आनस्तु तदा वालिनाभि द्रुतो ह्ययं पुनरावृत्य सहसा प्रस्थितोऽहं तदा विभो पुनरावर्तमानस्तु वालिनाभिद्रुतो द्रुतं दिशस्तस्यास्ततो भूयः प्रस्थितो दक्षिणां दिशं विन्ध्यपादपः सङ्कीर्णं चन्दनद्रुमशोभिताम् द्रुमशैलान्तरे पश्यन् भूयो दक्षिणतो पराम् अपरां च दिशां प्राप्तो वालिनां सुमभिद्रुतः स पश्यान् विविधान् देशानस्तं च गिरिसत्तमं प्राप्य चास्तं गिरिश्रेष्ठम् उत्तरं सम्प्रधावितः। हिमवन्तं च मेरुं च समुद्रं च यथोत्तरं यदा नविन्दे शरणं वालिना समभिद्रुतः। ततो मां
बुद्धि संपन्नो हनुमान वाक्यम अब्रवीत इदानीं मे स्मृतं राजन् यथा वाली हरीश्वरः मतंगेन तदा शक्तो ह्यसिमन्नाश्रम मंडले प्रविशेद्यति वा वाली मूर्धास्य शतगा भवेत् शतदा भवेत् तत्र वाससुखोऽस्माकं निरुद्विग्नो भविष्यति तत्र पर्वतमासाद्य ऋष्यमूकं नृपात्मज न विवेश तदा वाली मदङ्गस्य भयात् तदा एवं मया तदा राजन् प्रत्यक्षम् उपलक्षितम् पृथ्वीमण्डलं सर्वं गुहामस्म्यागता आगतस्ततः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे षट्चत्वारिंशः सर्गः।